श्रीगणेशाय नमः। हरि ओम गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्म गायत्री त्रिष्टुप्जगत्यनुष्टुपङ्क्त्या सह बृहतुष्णिः ककुप्सूचिभिः शम्यन्तु त्वा द्विपदा चाश्च दुःपदा त्रिपदा चाश्च षट्पदाः विछन्दा चाश्च सछन्दाः सूचिभिः शम्यन्तु त्वा सह स्तोमाः सह छन्दस आवृतः सह प्रमारिकयः सप्तदैव्याः पूर्वे काम्पन्था मनुदृश्य धीरा अन्वानेभिरेरत्यो नरश्मिन्न जजाग्रतो दूरमुदैति दैवन्तदु सुप्तस्य तथैवैति दूरङ्गमञ्ज्योतिकां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदधे कुधीराः यदपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुदचेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मानरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजयोगुः यस्मिन् प्रतिष्ठिता रचनाभा विवाराः यस्मिंश्चित्तगुं सर्वमोदं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारतिरश्वानिव जन्मनुख्याने नीयते भीषुभिर्वाजिन इव यत्प्रतिष्ठं जदजिरञ्ज विष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ओम सहस्रशीरिका पुरुषः सहस्राक्षः सहस्रपाद स भूमिगुं सर्वतस्मृत्वात्यतिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उदामितत्वशेषानो जदन्नेनातिरोहति एतावानस्य महिमातो ज्यायाश्च पूरुकः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयपूरुकः पादोस्येहा भवत् पुनः ततो विक्रमं विक्रामस्सासनान शने अभि ततो विराट जायत विराजो अधिपूरुकः स जातो अत्यर्जत पश्चात् भूमिमतो पुरः तस्माज्ञा सर्वभूतः संवृतं मृगदाज्यम् वसुस्ताशक्रे वायव्या नारण्या ग्राम्याश्च ये तस्माज्ञा सर्वभूतरिजः सामानिजनिरे छन्दागुंसिजनिरे तस्मादजायत तस्मादश्वा अजायन्त जे केचो भयादतः गावो हजनिरे तस्माजाता अजावयः तं यज्ञं वरेहि प्रोक्षन् पुरुकं जातमग्रतः तेन देवा अयजन्त साध्यारिकयश्च ये यत्पुरुकं व्यदधुः कथिता व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरो पादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरो तदस्य च वैश्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्रोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शेषणोद्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रान् तथा लोकान् अकल्पयन् यत्पूर्वेण हविका देवा जन्यमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीक्मयितः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवाचितिगन्तन्वाना अवधन् पूर्वकं पशुम् यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न देहनागं महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संवृतः पृथिव्यैरसा च विश्वकर्मणः समवर्तताग्रे तस्य तुष्टाभीतरूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुकं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वातिमितुमेति नान्यः पन्था विद्यते यनाय प्रजापतिशरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य जोनिं परिपश्यन्ति धीरा तस्मिन् हतस्रुभुवनानि विश्वा जो देवेभ्य आदवति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् तस्त्वैवं ब्राह्मणो विद्यास्य देवा असन्वशे श्रीशते लक्ष्मीश पत्न्यां अहोरात्रे पार्श्वे नक्षत्राणि रूपमसि नोऽभ्यातं ईशन्निकाण मुम्मैकाण सर्वलोकं मैकाण हरिः ओम आशुभूषिषानो भृगभो न भीमो घनागनः शोभणशरिकणीनाम् संक्रन्दनो निमिक एकवीरः शतगुंसेना अजयसाकमिन्द्रः संक्रन्दनेनानिमिकेन जिषुणा जुत्कारेण दुष्यवनेन धृष्णुना तदिन्द्रेण जयत सहत्वं जुधो नर इकुहस्तेन वृष्णा स इकुहस्तैः सनिकङ्गिभिर्वशी सकुशिष्टा स युध इन्द्रो गणेन सकुं सुष्ठति सोमपाबाहु सृद्धृधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीयारथेन रक्षोहामित्रा अपबाधमानः प्रपञ्चन् सेनाः प्रमिणो जुधा जयन्नस्माकमेध्य वितारथानाम् बलविज्ञास्तविरः प्रवीरः सहस्वान्वाजी सहमानग्रह अभिवीरो अभिसत्वा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोवित
गोत्रभिदङ्गो विदं वज्रबाहुञ्जयन्तमजमप्रमृणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुसगुं रभध्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः सतमन्युरिन्द्रः दुष्यवनः प्रदनाकाटयित्योष्माकगुं सेना अवतु प्रयुत्सो इन्द्र आसानेता बृहस्पति दक्षिणायज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीना जयन्तीनामरुतो जन्तु ब्रह्म इन्द्रश विष्णो वरुणस्य राज्ञ आदित्यानामरुता कुशर्तौ ब्रह्म महामनसां भुवनचवानां घोघो देवानां जयतामुदस्थात उद्धरिकयमघवन्नायुधान्विसद्वनामामकानामनाकुशि उद्वृत्रहन्वाजिना वाजिना नुद्रतानां जयता जन्तु घोकाः अस्माकमिन्द्रः समृते कुध्वजे कुष्माकञ्जा इकवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तस्मा उदेवा अवताह वेको अमीकाञ्चितं प्रतिलोभयन्ति गृहाणाङ्गानभे परेहि अभिप्रेहि निर्दहर्षुलोकैरन्धेनामित्रास्तमसा सजन्ताम् अवशिष्टा परापत सर्वे ब्रह्म सकुशिते गच्छामित्रान् प्रपद्य स्वामीकां कञ्चनोचिकः प्रेता जयता नर इन्द्रो वः सर्वजच्छतो उग्रावः सन्तु बाहवो नादृढ्या जता सथ असौजासेना मरुतः परे कामभ्यैति न ओजसा स्पर्धमाना ताङ्गोहत तमसा पव्रतेन जतामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमाराभिषिका इव तन्न इन्द्रो बृहस्पतिरदितिः सर्वजच्छतो विश्वाः सर्वजच्छतो मर्माणि ते वर्मणा छादयामि सोमस्वा राजा मृतेनानुवस्ताम पुरोर्वर्यो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु हरिः ओमा बिभ्राट् बृहतीवतु सौम्यं मध्वायुर्दधत्यपता भविहृतम् वातजूतो जो अभिरक्षतित्मना प्रजाः पुपोकपुरुधा विराजति उदुत्यञ्जातवेदसन्देवं वहन्ति केतवः दृशे विश्वायु सूर्यम् येनापावकचक्षुषाभुर्नियन्तं जना अनु त्वं वरुणपशसि देव्यावध्वजो आगतगुं रथेन सूर्यध्वजा मध्वाजत्यगुं समञ्जाते तं प्रत्यथायं वेन शिरं देवानाम् तं प्रत्यथा पूर्वता विश्वधेमता ज्येष्ठतातिं बर्हि खदगुसर्विदम् प्रतीचीनं विजनन्दोहसे धुनिमा शुञ्जयन्तमनुयाशु वर्धसे अयं वेनश्चोदय कृष्णिगर्भा ज्योतिर्जरायुरजसोऽभिमाने इममपाकुसङ्गमे सूर्यस्य शिशुन्न विप्रामतिभिरिहन्ति चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्नाद्या वा पृथिवी अन्तरिक्षकुं सूर्य आत्मा जगतस्तस्थुखश्च आन इडाभिर्विदते सुषति विश्वानरः सविता देव एतु अपि यथा जुवानो मसथानो विश्वं जगदभिद्वे मनीखा जगद्गच्छवित्रहन्नुदगा अभिसूर्य सर्वन्तदिन्द्रते वशे तरर्विश्वदर्शतो ज्योतिस्कृतस्य सूर्य विश्वमाभासि रोचनम् तत्सूर्यस्य देवत्वन्तन्महित्वं मध्याकर्तोर्विततगुं सञ्जभार यदेतयुक्तहरितः सतस्तादात्रीवासस्तनुतेऽसिमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं किरणुते जोरूपस्थे अनन्तमन्यदृशदृशपाजः कृष्णमन्यधरितः संहरन्ति बड्मः असि सूर्यबडादित्यमः असि महस्ते सतो महिमा पनशतेद्धा देवमः असि वत्सूर्यसर्वसा महा असि सत्रा देवमः असि मह्ना देवानाम सूर्यः पुरोहितो विभज्योतिरदाभ्याम् श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षत वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिमा अद्या देवा उदिता सूर्यस्य निरगुं हसः पिपिता निरवत्यात तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उतद्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं वर्त्यञ्च हिरण्ययेन सविता रथेन देवो जाति भुवनानि पश्यन् श्रीगणेशाय नमः हरिः ओम नमस्ते रुद्रमन्यभूतोतैकवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी दयानस्तन्वाशन्तमया गिरिशन्ताभिचाकशीः जामिकुं गिरिशन्तहस्ते बिभर्गस्तवे शिवां गिरित्रतां कुरुमा हि पुंसीः पुरुकं जगत शिवेन वचसा त्वा गिरिशाचा वदामसि यथा नः सर्वमि जगदक्ष्मगुं सुमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिकक अयुंश्च सर्वाञ्जम्भयन् सर्वाश्च जातु धान्यो धराचीः परासुव असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चैनकुं रुद्रा अभितो दिक्षु श्रुताः सहस्रशो वैकागुहेण ईमहे असौजोपसर्पति नीलग्रीवो विरोहितः उतैनं गोपा अदृशन्नदृशन्नुदः जः सदृष्टो मृणयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अथोजे अस्य सत्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तु वयो राज्ञोर्याम जाश्चते हस्तैकवः पराता भगवोपप विद्यन्धनुः कप्रतिनो विशल्यो बाणवा उत अनेसन्नस्य जा इकव आभुरस्य निकङ्गधिः जाते हेतिर्मी धृष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्तमयक्ष्मया परिभुज वरिते धन्वनो हेतिरस्मान् विरणको विश्वतः अथो जयकुधिस्तवारे असमन्निधे हितम् अवदत्य धनुष्टुपुं सहस्राक्षशते कुधे निशीर्जसल्याना मुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय विष्णवे उभाभ्यावतते नमो बाहुभ्यान्तव धन्वने मानो महान्तमुतमानो अर्भकं मानो क्षन्तमुतमानभुक्षितं मानो बधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिकः
मानसो केतनये मान आयुखिमानो गोकुमानो अश्वे कुरीरिकः मानो वीरानुद्रभामिनो बधीरिह विद्मन्तः सदमित्वा हवामहे नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः शपिञ्जराय त्विकीमते पतीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो पप्लुषाय व्याधिने नानां पतये नमो नमो भवस्य हेते जगतां पतये नमो नमो रुद्रायाततायिने क्षेत्राणां पतये नमो नमः सूताय हन्ते वनानां पतये नमो नमो रोहिताय पतये वृक्षाणां पतये नमो नमो भवन्तये वारिवस्कृतायौषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उच्चे घोखाय क्रन्दयते पतीनां पतये नमो नमः कृष्णाय तया धावते सत्त्वनां पतये नमो नमः सहमानाय व्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो पञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिण इकुधिमते तस्कराणां पतये नमो नमः श्रिकायभ्यो जिघागुंसदिभ्यो मुष्टां पतये नमो नमो सिमभ्यो नतञ्जरभ्यो विकृन्तानां पतये नमः नम उष्णीकिणे गिरिचराय कुलुञ्चानां पतये नमो नम इकुमभ्यो धन्वायभ्यो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यो नमो नम आयुषभ्यो सिद्धभ्यो नमो नमो विसृजभ्यो विद्युद्भ्यो नमो नमः सुपद्भ्यो जागृभ्यो नमो नमः शयानेभ्य आसीनेभ्यो नमो नमस्तिष्ठभ्यो धावद्भ्यो नमो नमः सभाभ्यः सभापतिभ्यो नमो नमो श्वेभ्यो श्वपतिभ्यो नमो नम आव्याधिनेभ्यो विविध्यन्तीभ्यो नमो नम उगणास्त्रिगुंहतीभ्यो नमो नमो गणेभ्यो गणपतिभ्यो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यो नमो नमो गसेभ्यो गसपतिभ्यो नमो नमो विरूपेभ्यो विश्वरूपेभ्यो नमो नमः सेनाभ्यः सेनानिभ्यो नमो नमो रथिभ्यो अरथेभ्यो नमो नमः क्षत्रिभ्यः सङ्ग्रहीतृभ्यो नमो नमो महद्भ्यो अर्भकेभ्यो नमः नमः तक्षभ्यो रथकारेभ्यो नमो नमः कुलालेभ्यः कर्मारेभ्यो नमो नमो निकादेभ्यः पुञ्जिष्ठेभ्यो नमो नमः शनिभ्यो मृगयुभ्यो नमो नमः सुभ्यः स्वपतिभ्यो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमः नीलग्रीवाय च शितिकण्ठाय च नमः कपदिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो ईर्षयाय च शिपिविष्टाय च नमो मीदुष्टमाय चेकुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च परकीयसे च नमो वृद्धाय च सवृद्धे च नमो क्रियाय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्राय च शीभ्याय च नमः ऊर्व्याय च वसन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपकल्पाय च नमो जघन्याय च वृण्याय च नमः सोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च अवसान्याय च नमः उर्वजाय च खल्याय च नमो वन्याय च कक्षाय च नमः स्रवाय च प्रतिस्रवाय च नमः आशुकेणाय च सुरथाय च नमः शूराय च भभेदिने च नमो बिल्मिने च कवचिने च नमो पर्मिणे च भरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो विष्णवे च प्रमिषाय च नमो निकङ्गिणे च गुदिमते च नमस्तीक्ष्णे खवे च युधिने च नमः स्वायुधाय च सुतन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः ऊप्याय च भट्याय च नमो वीध्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्घ्याय च वर्घ्याय च नमो वात्याय च रेख्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवधाय च दूरेवधाय च नमो अन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः आर्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः तीर्थ्याय च कुल्याय च नमः शप्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः किंकुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमः हिरण्याय च प्रपथ्याय च नमो वृज्याय च गोष्ठ्याय च नमः तल्प्याय च गेह्याय च नमो हृदयाय च निवेप्याय च नमः काट्याय च गह्वरेष्ठाय च नमः सुख्याय च हरित्याय च नमः पागुसप्याय च रजस्याय च नमो लोप्याय च ओलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णशदाय च नमः उद्गुरमाणाय च अभिघ्नते च नमः आकिदते च प्रकीदते च नमः इकुकिभ्यो धनुकिभ्यो नमो नमो वः कीरिकेभ्यो देवानागुहृदयेभ्यो नमो विजिन्वत्केभ्यो नमो विक्षणत्केभ्यो नम आनिरहतेभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहित आसां प्रजानाम् एकां पशूनां मा भेर्मारोन्मोचनः किञ्चनाममत इमा रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतीः यथा समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं वा जाते रुद्रशिवा तनूः शिवा विश्वाहा भेकजी शिवा रुद्रस्य भेकजी तयानो मृडजीवसे परिणो रुद्रस्य हे त्रिवेणतु परित्वेकस्य दुर्मतिरकायोः अवतिरा मगवद्भ्यस्तनुकमी धृष्टोकायत नयाय मृड मीधृष्टम शिवतम शिवो नः सुमना भव वरमे भिक्ष आयुधन्निधाय कृतिं वसान आचर पिनाकं बिभ्रदागहि विकिन्द्रविलोहित नमस्ते अस्तु भगवः
जाते सहस्रकं हेतयो न्यमस्मन्निव पन्तुताः सहस्राणि सहस्रसो बाहो सवहेतयः तासामीशानो भगवः पराचीना मुखाकृति असङ्ख्याता सहस्राणि ते रुद्रा अधिभूम्यां देखादु सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेन्तरिक्षे भवाधि देखादु सहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठा देवकुं रुद्राहुपसृताः देखागुसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः सर्वा अधः क्षमाचराः देखागुसहस्रयोजने वधन्वानि तन्मसि ये वृक्षे कुशपिञ्जरा नीलग्रीवा विलोहिताः देखागुसहस्रयोजने वधन्वानि तन्मसि ये भूतानामधिपतयो विशिकाशः कपदिनः देखागुसहस्रयोजने वधन्वानि तन्मसि ये पथां पथि रक्षयैलकृता आयुजुदः देखागुसहस्रयोजने वधन्वानि तन्मसि ये तीर्थानि प्रचरन्ति श्रीकाहतानि कङ्गिणः देखागुसहस्रयोजने वधन्वानि तन्मसि जेन्नेखु विविध्यन्ति पात्रे खुपिबतो जनान्न देखागुसहस्रयोजने वधन्वानि तन्मसि जहेतावन्तश्च भूयागुसहस्रो रुद्राभितस्थिरे देखागुसहस्रयोजने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जेति विजेकाम्बरिकमिकवः तेभ्यो दश प्राचीर दश दक्षिणा दश पतिचिर दशोदीचिरदशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्विक्मो जश्चनो द्वेष्टितमेकाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जेन्तरिक्षे जेखाम्पातैकवः तेभ्यो दश प्राचीर दश दक्षिणा दश पतिचिर दशोदीचिरदशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्विक्मो जश्चनो द्वेष्टितमेकाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जय पृथिव्यां जेकामन्नमिकवः तेभ्यो दश प्राचीर दश दक्षिणा दश पतिचिर दशोदीचिरदशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्विक्मो जश्चनो द्वेष्टितमेकाञ्जम्भे दद्मः हरिः ओम भयगुं सोमभृते तव मनस्तनूखु बिभ्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्राम्बिकया तञ्जुखस्व स्वाहैकते रुद्रभाग आकुस्ते पशुः और्ध्रमदीमशवदेवन्त्र्यम्बकं वा यथानोपस्य सस्करद्यथानः स्त्रेयसस्करद्यथानोऽभ्यवसाय यात भेखजमसि भेखजङ्गवेश्वाय पुरुकाय भेखजं वा सुखं मेकाय मेक्यै यं वदञ्जजामहे सुगन्धिं पुष्टिवर्धनं कृपारुगमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यं वदञ्जजामहे सुगन्धिं प्रतिवेदनं उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः एतते रुद्रावसन्तेन परो मूजवतो धीः अवततधन्वापि नाकावसः कृतिवासा अहिगुंसन्नः शिवोधीः त्रयायुखं जमदग्नेः कश्यपश्च त्रयायुखं यद्देवे त्रयायुखं तन्नो अस्तु त्रयायुखं शिवो नामासि स्वधिस्ते पिता नमस्ते अस्तु मामाहिगुंसीः देवत्रयाम्यायुखेनाद्याय प्रजननाय राय स्फोकाय सुगजास्त्वाय सुवीर्याय हरिः ओम उग्रश्च भीमश्च ध्वान्तश्च धूनिश्च सा संवंशाभिगुवाच विक्षिपः स्वाहा अग्निकुं हृदयेनाशनिकुं हृदयाग्रेण पशुपतिं कृष्णहृदयेन भवञ्जग्ना सर्वं तस्नाभ्यामीशानं मन्युना महादेवमन्तः परिषप्येनो ग्रन्थेवं वरिष्ठुना वसिष्ठहनोः शृङ्गेनि घोषाभ्याम् उग्रल्लोहितेन मित्रगुं सौवृत्तेन रुद्रन्दोर्वत्येनेन्द्रं प्रक्रीडेन मरुतो न बलेन साध्यान् प्रमुदा भवस्य कण्ठकुं रुद्रशान्तः पार्श्वं महादेवस्य च किचवस्य वनिष्ठुः पशुपतेः पुरी तथा लोमभ्यः स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा वेदोभ्यः स्वाहा मागुसेभ्यः स्वाहा स्नाभ्यः स्वाहा स्तभ्यः स्वाहा मजभ्यः स्वाहा रेतसे स्वाहा पायुवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा सञ्जासाय स्वाहा व्यासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तताय स्वाहा घर्माय स्वाहा निकृते स्वाहा प्रायश्चित्ते स्वाहा भीकजाय स्वाहा जमाय स्वाहा अन्तकाय स्वाहा वित्तवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा या वा पृथिवीभ्यः स्वाहा हरिः ओम वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे गतुश्च मे स्वरश्च मे श्लोकश्च मे सर्वश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे चन्द्रेण कल्पन्तां प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च म आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे परञ्च मे चन्द्रेण कल्पन्तां ओजश्च मे सहश्च महात्मा च मे तनुश्च मे शर्म च मे वर्म च मे गानि च मे स्थीनि च मे वरूपि च मे शरीराणि च म आयुश्च मे जरा च मे चन्द्रेण कल्पन्तां ज्येष्ठं च आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जयमा च मे महिमा च मे परिमा च मे प्रतिमा च मे वरिकिमा च मे द्रागिमा च मे वृद्धं च मे वृद्धिश्च मे चन्द्रेण कल्पन्तां सत्यं च मे श्रद्धा च मे जगं च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिक्षमाणं च मे सूक्तं च मे सुकृतं च मे जनेन कल्पन्तां
ऋतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सुखाश्च मे सुदिनञ्च मे जनेन कल्पन्ताम् जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संहिच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसोश्च मे सीरञ्च मे लयश्च मे जनेन कल्पन्ताम् स्रञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रविणञ्च मे भद्रञ्च मे श्रेयश्च मे वसीयश्च मे जशश्च मे जनेन कल्पन्ताम् ऊच्च मे सोदृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधुच मे सखिश्च मे सपीतिश्च मे कृतिश्च मे विष्टिश्च मे जयत्रञ्च महोद्भिद्यञ्च मे जनेन कल्पन्ताम् रविश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे पूर्णञ्च मे पूर्णतरञ्च मे उयवञ्च मे क्षितञ्च मे नञ्च मे सुश्च मे जनेन कल्पन्ताम् वितञ्च मे वेद्यञ्च मे भूतञ्च मे भविकञ्च मे सुगञ्च मे सुपथ्यञ्च मरिथञ्च मरितिश्च मे कृतञ्च मे कृतिश्च मे मतिश्च मे सुमतिश्च मे जनेन कल्पन्ताम् प्रियश्च मे जवाश्च मे माघाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे णवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे वसूराश्च मे जनेन कल्पन्ताम् अश्मा च मे मृत्तिकाश्च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे श्यामञ्च मे लोहञ्च मे सीसञ्च मे तपुच मे जनेन कल्पन्ताम् अग्निशम आपश्च मे विरुद्धश्च मे ओकधयश्च मे कृष्णपस्याश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे जनेन कल्पन्ताम् वसुच मे वसतिश्च मे कर्म च मे शतिश्च मे अर्थश्च एमश्च इत्याच मे गतिश्च मे जनेन कल्पन्ताम् अग्निशम इन्द्रश्च मे सोमश्च इन्द्रश्च मे सविता च इन्द्रश्च मे सरस्वती च इन्द्रश्च मे भूखा च इन्द्रश्च मे बृहस्पतिश्च इन्द्रश्च मे जनेन कल्पन्ताम् मित्रश्च इन्द्रश्च मे वरुणश्च इन्द्रश्च मे धाता च इन्द्रश्च मे त्वष्टा च इन्द्रश्च मे मरुतश्च इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जनेन कल्पन्ताम् पृथिवी च इन्द्रश्च मे अन्तरिक्षं च इन्द्रश्च मे द्यौश्च इन्द्रश्च मे समाश्च इन्द्रश्च मे नक्षत्राणि च इन्द्रश्च मे दिशश्च इन्द्रश्च मे जनेन कल्पन्ताम् अपुंसश्च मे रश्मिश्च मे दाभश्च मे धिपतिश्च मे उपापुंसश्च मे इन्द्रजामश्च मे ऐन्द्रवायवश्च मे मैत्रावरुणश्च मे आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्ती च मे जनेन कल्पन्ताम् आग्रयश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे निकेवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पाग्नीवतश्च मे हारियोजनश्च मे जनेन कल्पन्ताम् सृचश्च मे चमसाश्च मे वायुव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे धिकवडी च मे भूतभ्यश्च मे आधवनीयश्च मे वेदिश्च मे वरिश्च मे वपितश्च मे स्वकाकारश्च मे जनेन कल्पन्ताम् अग्निश्च मे घर्मश्च मे कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे नितिश्च मे द्यौश्च मे गुलयः शतवरयो दिशश्च मे जनेन कल्पन्ताम् रथञ्च मलितवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे ऊर्ध्वष्टि मे बृहद्रथन्तरे च मे जनेन कल्पन्ताम् एका च मे तिस्रश्च मे तिस्रश्च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च मे एकादश च मे एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च मे एकविंशतिश्च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशतिश्च मे एकत्रिंशतिश्च मे त्रयस्त्रिंशतिश्च मे जनेन कल्पन्ताम् चतुस्रश्च मे ष्टौ च मे ष्टौ च मे द्वादश च मे द्वादश च मे षोडश च मे षोडश च मे विंशतिश्च मे विंशतिश्च मे चतुर्विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे जनेन कल्पन्ताम् रविश्च मे द्रवीश्च मे द्वितीयाश्च मे द्वितीयोहि च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवसश्च मे त्रिवसा च मे तृजवाश्च मे तृजोहि च मे जनेन कल्पन्ताम् अष्टवाच मे अष्टौहि च मे उक्षा च मे वशा च मे ऋभश्च मे बेहश्च मे नृपाश्च मे धेनुश्च मे जनेन कल्पन्ताम् वाजाय स्वाहा वृषभाय स्वाहा पिजाय स्वाहा क्रतवे स्वाहा वसवे स्वाहा पदये स्वाहा हे मुग्धाय स्वाहा मुग्धाय वै नपुंसिनाय स्वाहा विनपुंसिन आद्यायनाय स्वाहान्त्याय भौवनाय स्वाहा भुवनशपतये स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा इयन्ते राणिग्राय जन्तासि जमन ऊर्जे त्वा विष्टे त्वा प्रजानां त्वाधिपत्याय आयुजनेन कल्पतां प्राणो जनेन कल्पतां चक्षुजनेन कल्पतां श्रोत्रं जनेन कल्पतां वाग्जनेन कल्पतां मनोजनेन कल्पतां आत्मा जनेन कल्पतां ब्रह्मा जनेन कल्पतां ज्योतिर्जनेन कल्पतां गुस्वर्जनेन कल्पतां कृष्णं जनेन कल्पतां चित्रयो जनेन कल्पतां स्तोमश्च जजुश्च ऋचसामश्च बृहच्च रथन्तरञ्च स्वदेवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूम वे स्वाहा हरि ओम मारिचं वाचं प्रपदे वरोजजुः प्रपदे सामं प्राणं प्रपदे चक्षुः श्रोत्रं प्रपदे वागोजः सहोजो मयि प्राणापानौ जन्मे चित्रं चक्षुः हृदयस्य मनसो वातन्द्रणं बृहस्पतिर्मे तद्दधातु तन्नो भवतु भुवनस्य चष्पतिः भूर्भुवः स्वः
कया ऋषिद आभूदूते सदा कृतः सखा कया सतिष्ठया भृता यस्त्वा सत्यो मदा नाम गोहिष्ठो वसदन्तसः दृढा चिदा विजिर्वसु अभिपुनः सहीना भविता चरित्रेणाम शतं भवास्योतिभिः कया तन्न उद्याभिप्रबन्धसे विखन्न कया स्तोत्रभ्य आवर इन्द्रो विसुसिरायति शन्नो वस्तुधिपदे शञ्चतस्पदे शन्नो मित्रः शं वरुणः सन्नो भवत्वर्जमा सन्नो इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः सन्नो बाधः भवतागुसन्नस्तपतसूर्यः सन्नः कणिकदेवः पर्जन्यो अभिवरिकतु आहानिशं भवन्तु नः शकुं रात्रिः परिधीयताम सन्न इन्द्राग्निः भवताम गोभिः शन्न इन्द्रा वरुणारातभ्या शन्न इन्द्रा पूषणावाजसादोषमिन्द्रा सोमा सुविताय शञ्जोः शन्नो देवीरविष्णय आपो भवन्तु पीतये शञ्जोरविस्रवन्तु नः स्योना पृथिविनो भवानक्षरा निवेशनी जच्छानः सर्वसप्रहाः आपो हृष्टावयो भुवस्तान ऊर्जे ददातरा महेरणाय चक्षसे जो वः शिवतमो रसस्तस्य भाजयते हरः सतीरिव मातरः तस्मारङ्गमामभोजसथयाय जिन्मथ आपो जनयथा च नः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि हृदयत्रिगुहमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्याः चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे हृदयत्रिगुहमा ज्योक्ते सन्दृशिजिव्या सञ्ज्योक्ते सन्दृशिजिव्या सम्म नमस्ते हरसे शोचिके नमस्ते अस्वचिके अन्यास्ते अस्मतरन्तु हेतयः पावको सभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनैक्नवे नमस्ते भगवन्नस्तु जतः स्वः समीहसे जतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान आपो भयः सन्तु दुर्मित्रिया तस्मै सन्तु जोस्माद्वेष्टिजं च वयं कृमः तचक्षुर्देव हितं पुरस्तात् शुक्रमुचरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं प्रभवाम शरदः शतमदीनाः स्याम शरदः शतं भूयश शरदः शरात् हरिः ओम स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु पयः पृथिव्यां पय ओकधीकुपयो दिव्यन्तरिक्षे पयोधाः वयस्वतीः परिसः सन्तु मह्यम् विष्णोरराटमसि विष्णोः अष्टत्रयस्थो विष्णोः स्यूरसि विष्णो ध्रुवोऽसि वैष्णवमसि विष्णुवेत्वा अग्निदेवता पातो देवता सौजो देवता चन्द्रमा देवता पशवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता सत्यो जातं प्रपद्यामि सत्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो शिवो नामास स्वधितिस्ते पिता नमस्ते अस्तु मामाहि पुंसीः देवतयाम्यायुखेन्नाद्याय प्रजननाय रायस्पोकाय सुप्रजास्वाय सुवीर्याय विश्वादिदेव सवितर्दुरितानि परासव जतभद्रं तन्न आसव द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ सर्वे कामवारिकवेदानागुरसो यस्साम सर्वे काम्येव हिनवेदवेदानागुरसेना विकिञ्चति ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु यदक्षरं पदं भ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर प्रसीद शिवशङ्कर अनेन कृतेन श्रीरुद्राभिषेकपाठकर्मणा श्रीभवानी शङ्कर महारुद्रः प्रीयतां न मम श्रीसाम्ब सदाशिवार्पणमस्तु।